नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। अथ पूर्वांगपूजा। आचम्य अच्युताय नमः, अनन्ताय नमः, गोविन्दाय नमः। केशव, नारायण, माधव, गोविन्द, विष्णु, मधुसूदन, त्रिविक्रम, वामन, श्रीधर, ऋषिकेश, पद्मनाभ, दामोदर। शुक्लाम्बरधरम् विष्णुम् शशिवर्णम् चतुर्भुजम् प्रसन्नवदनम् ध्यायेत् सर्वविघ्न उपशान्तये। अयम् मुहूर्तः सुमुहूर्तोऽस्त्विति भवन्तो महान्तो न गृह्णन्तो। अयम् मुहूर्तः सुमुहूर्तोऽस्तु। तदेव लग्नम् सुदिनम् तदेव ताराबलम् चन्द्रबलम् तदेव विद्याबलम् दैवबलम् तदेव लक्ष्मीपते ते अङ्घ्रियुगम् स्मरामि। प्राणायामम्। ॐ भूः ॐ भुवः ॐ सुवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ॐ तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओमापः ज्योतिरसः अमृतम् ब्रह्म भूर्भुवः सुवरोम्। सङ्कल्पम्। ममोपात्त समस्त दुरितक्षयद्वारा श्रीपरमेश्वरप्रीत्यर्थम् करिष्यमाणस्य कर्मणः निर्विघ्नेन परिसमाप्त्यर्थम् आदौ विघ्नेश्वरपूजाम् करिष्ये। उपस्पृश्य आसनपूजा। पृथिव्याः मेरुपृष्ठऋषिः सुतलम् छन्दः कूर्मो देवता। पृथिवी त्वया धृता लोका देवी त्वम् विष्णुना धृता। त्वम् च धारय माम् देवी पवित्रम् कुरु चासनम्। घण्टापूजा। आगमार्थम् तु देवानाम् गमनार्थम् तु रक्षसाम्। घण्टारवम् करोम्यादौ देवताह्वानलाञ्छनम्। अथ विघ्नेश्वरपूजा। अक्षतान् गृहीत्वा गणानान्त्वा गणपतिहुम् अवामहे कविम् कवीनामुपमश्रवस्तमम्। ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पतान शृण्वन्नो दिभिः सीदसादनम्। अस्मिन् हरिद्राबिम्बे महागणपतिम् ध्यायामि महागणपतिम् आवाहयामि। महागणपतये आसनम् समर्पयामि। महागणपतये अर्घ्यम् समर्पयामि। महागणपतये पाद्यम् समर्पयामि। महागणपतये आचमनीयम् समर्पयामि। महागणपतये औपचारिकस्नानम् समर्पयामि।
महागणपतये स्नानानन्तरम् आचमनीयम् समर्पयामि महागणपतये वस्त्रार्थम् अक्षतान् समर्पयामि महागणपतये यज्ञोपवीतार्थम् अक्षतान् समर्पयामि महागणपतये गन्धान् धारयामि महागणपतये गन्धस्योपरि अक्षतान् समर्पयामि महागणपतये अलङ्करणार्थम् अक्षतान् समर्पयामि महागणपतये हरिद्राकुङ्कुमम् समर्पयामि पुष्पैः पूजयामि ॐ सुमुखाय नमः ॐ एकदन्ताय नमः ॐ कपिलाय नमः ॐ गजकर्णकाय नमः ॐ लम्बोदराय नमः ॐ विकटाय नमः ॐ विघ्नराजाय नमः ॐ गणाधिपाय नमः ॐ धूमकेतवे नमः ॐ गणाध्यक्षाय नमः ॐ फालचन्द्राय नमः ॐ गजाननाय नमः ॐ वक्रतुण्डाय नमः ॐ शूर्पकर्णाय नमः ॐ हेरम्बाय नमः ॐ स्कन्दपूर्वजाय नमः ॐ महागणपतये नमः नानाविध परिमलपत्रपुष्पाणि समर्पयामि धूपार्थम् दीपार्थम् अक्षतान् समर्पयामि नैवेद्यम् ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् देवसवितप्रसूवा सत्यम् दुर्तेन परिषिञ्जामि अमृतमस्तु अमृतोपस्तरणमसि स्वाहा ॐ प्राणाय स्वाहा ॐ अपानाय स्वाहा ॐ व्यानाय स्वाहा ॐ उदानाय स्वाहा ॐ समानाय स्वाहा ॐ ब्रह्मणे स्वाहा ब्रह्मणिव आत्मामृतत्वाय महागणपतये गुडगण्ड कदलीफल निवेदनम् समर्पयामि मध्ये मध्ये पानीयम् समर्पयामि अमृतापिधानमसि उत्तरापोषणम् समर्पयामि ताम्बूलम् समर्पयामि नीराजनम् समर्पयामि नीराजनानन्तरम् आचमनीयम् समर्पयामि प्रार्थना वक्रतुण्ड महाकाय सूर्यकोटि समप्रभ अविघ्नम् कुरु मे देव सर्वकार्येषु सर्वदा गणपतिप्रसादम् शिरसा गृह्णामि प्राणायामम् ॐ भूः ॐ भुवः ॐ सुवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ॐ तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओमापः ज्योतिरसः अमृतम् ब्रह्म भूर्भुवस्सुवरो सङ्कल्पम् ममोपात्त समस्त दुरितक्षयद्वारा श्रीपरमेश्वरप्रीत्यर्थम् शुभे शोभने मुहूर्ते आद्यब्रह्मणः द्वितीयमरार्धे श्रीश्वेतवराहकल्पे वैवस्वतमन्वन्तरे 28तमे कलियुगे प्रथमे पादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोः दक्षिणे पार्श्वे शकाब्दे
अस्मिन् वर्तमाने व्यावहारिके प्रभवादि 6 संवत्सराणाम् मध्ये नाम संवत्सरे ऋतौ मासे पक्षे अयने शुभदितौ वासरयुक्तायाम् नक्षत्रयुक्तायाम् च एवम् गुण विशेषण विशिष्टायाम् अस्याम् शुभदितौ गोत्रोद्भवस्य नामधेयस्य धर्मपत्नी समेतस्य मम सकुटुम्बस्य क्षेमस्थैर्य वीर्यविजय आयुरारोग्य ऐश्वर्याणाम् अभिवृद्ध्यर्थम् समस्तमङ्गलावाप्त्यर्थम् समस्तदुरितोपशान्त्यर्थम् धर्मार्थ काममोक्ष चतुर्विध पुरुषार्थसिद्ध्यर्थम् चिन्तित मनोरथावाप्त्यर्थम् श्रीसत्यनारायणमूर्तिमुद्दिश्य श्रीसत्यनारायणप्रीत्यर्थम् यथाशक्ति षोडशोपचारपूजाम् करिष्ये तदङ्गम् गणपत्यादि पञ्चलोकपालपूजाम् आदित्यादि नवग्रहपूजाम् इन्द्राद्यष्टदिक्पालकपूजाम् च करिष्ये तदङ्गम् कलशपूजाम् च करिष्ये उपस्पृश्य श्रीगणपति उद्यापनम् गणानाम् त्वा गणपतिम् हवामहे कविम् कवीनामुपमश्रवस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पद आनशृण्वन्नोदिभिः सीदसादनम् श्रीमहागणपतये नमः यथास्थानम् प्रतिष्ठापयामि क्षेमाय पुनरागमनाय च कलशपूजा पुष्पाक्षतान् गृहीत्वा कलशस्य मुखे विष्णुः कण्ठे रुद्रः समाश्रितः मूले तत्र स्थितो ब्रह्मा मध्ये मातृगणा स्मृताः कुक्षौ तु सागराः सर्वे सप्तद्वीपावसुन्धरा ऋग्वेदोऽथ यजुर्वेदः सामवेदोऽप्यथर्वणः अङ्गैश्च सहिताः सर्वे कलशाम्बुः समाश्रिताः गङ्गे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धुकावेरी तीर्थेऽस्मिन् सन्निधिम् कुरु आयान्तु देवपूजार्थम् दुरितक्षयकारकाः अथ लोकपालपूजा अक्षतान् गृहीत्वा साङ्गम् सायुधम् सवाहनम् सशक्तिम् पत्नीपुत्रपरिवारसमेतम् गणपतिम् लोकपालम् ध्यायामि आवाहयामि साङ्गम् सायुधम् सवाहनम् सशक्तिम् पत्नीपुत्रपरिवारसमेतम् ब्रह्माणम् लोकपालम् ध्यायामि आवाहयामि साङ्गम् सायुधम् सवाहनम् सशक्तिम् पत्नीपुत्रपरिवारसमेतम् विष्णुम् लोकपालम् ध्यायामि आवाहयामि साङ्गम् सायुधम् सवाहनम् सशक्तिम् पत्नीपुत्रपरिवारसमेतम्
रुद्रम् लोकपालम् ध्यायामि आवाहयामि साङ्गाम् सायुधाम् सवाहनाम् सशक्तिम् पतिपुत्रपरिवारसमेताम् गौरीम् लोकपालिकाम् ध्यायामि आवाहयामि श्रीगणेशादिपञ्चलोकपालदेवताभ्यो नमः रत्नसिंहासनम् समर्पयामि पाद्यम् समर्पयामि अर्घ्यम् समर्पयामि आचमनीयम् समर्पयामि स्नानम् समर्पयामि शुद्धाचमनम् समर्पयामि वस्त्रम् समर्पयामि यज्ञोपवीतम् समर्पयामि गन्धान् धारयामि अक्षतान् समर्पयामि पुष्पाणि समर्पयामि धूपमाघ्रापयामि दीपम् दर्शयामि महानैवेद्यम् समर्पयामि ताम्बूलम् समर्पयामि मन्त्रपुष्पम् समर्पयामि समस्तोपचारान् समर्पयामि गणेशादिपञ्चलोकपालदेवता प्रसादसिद्धिरस्तु अथ नवग्रहपूजा अक्षतान् गृहीत्वा अस्मिन् मण्डले अधिदेवता प्रत्यधिदेवता सहितम् आदित्यग्रहम् ध्यायामि आवाहयामि अस्मिन् मण्डले अधिदेवता प्रत्यधिदेवता सहितम् सोमग्रहम् ध्यायामि आवाहयामि अस्मिन् मण्डले अधिदेवता प्रत्यधिदेवता सहितम् अङ्गारकग्रहम् ध्यायामि आवाहयामि अस्मिन् मण्डले अधिदेवता प्रत्यधिदेवता सहितम् बुधग्रहम् ध्यायामि आवाहयामि अस्मिन् मण्डले अधिदेवता प्रत्यधिदेवता सहितम् बृहस्पतिग्रहम् ध्यायामि आवाहयामि अस्मिन् मण्डले अधिदेवता प्रत्यधिदेवता सहितम् शुक्रग्रहम् ध्यायामि आवाहयामि अस्मिन् मण्डले अधिदेवता प्रत्यधिदेवता सहितम् शनैश्चरग्रहम् ध्यायामि आवाहयामि अस्मिन् मण्डले अधिदेवता प्रत्यधिदेवता सहितम् राहुग्रहम् ध्यायामि आवाहयामि अस्मिन् मण्डले अधिदेवता प्रत्यधिदेवता सहितम् केतुग्रहम् ध्यायामि आवाहयामि आदित्यादिनवग्रहदेवताभ्यो नमः आसनम् समर्पयामि पाद्यम् समर्पयामि आचमनीयम् समर्पयामि वस्त्रार्थम् यज्ञोपवीतार्थम् उत्तरीयार्थम् आभरणार्थंश्च अक्षतान् समर्पयामि गन्धान् धारयामि अक्षतान् समर्पयामि पुष्पैः पूजयामि ॐ आदित्याय नमः ॐ अङ्गारकाय नमः ॐ शुक्राय नमः ॐ सोमाय नमः ॐ बुधाय नमः ॐ बृहस्पतये नमः ॐ शनैश्चराय नमः ॐ राघवे नमः ॐ केतवे नमः नानाविध
परिमलपत्रपुष्पाणि समर्पयामि। आदित्यादिनवग्रहदेवताभ्यो नमः। धूपमाघ्रापयामि। दीपं दर्शयामि। महानैवेद्यं निवेदयामि। ताम्बूलं समर्पयामि। कर्पूरनीराजनं दर्शयामि। अनन्तकोटिप्रदक्षिणनमस्कारान् समर्पयामि। आदित्यादिनवग्रहदेवता प्रसादसिद्धिरस्तु। अथ इन्द्रादि अष्टदिक्पालकपूजा। अक्षतान् गृहीत्वा साङ्गं सायुधं सवाहनं सशक्तिं पत्नीपुत्रपरिवारसमेतम् इन्द्रं दिक्पालकं ध्यायामि। आवाहयामि। साङ्गं सायुधं सवाहनं सशक्तिं पत्नीपुत्रपरिवारसमेतम् अग्निं दिक्पालकं ध्यायामि। आवाहयामि। साङ्गं सायुधं सवाहनं सशक्तिं पत्नीपुत्रपरिवारसमेतम् यमं दिक्पालकं ध्यायामि। आवाहयामि। साङ्गं सायुधं सवाहनं सशक्तिं पत्नीपुत्रपरिवारसमेतम् निरृतिं दिक्पालकं ध्यायामि। आवाहयामि। साङ्गं सायुधं सवाहनं सशक्तिं पत्नीपुत्रपरिवारसमेतम् वरुणं दिक्पालकं ध्यायामि। आवाहयामि। साङ्गं सायुधं सवाहनं सशक्तिं पत्नीपुत्रपरिवारसमेतम् वायुं दिक्पालकं ध्यायामि। आवाहयामि। साङ्गं सायुधं सवाहनं सशक्तिं पत्नीपुत्रपरिवारसमेतम् कुबेरं दिक्पालकं ध्यायामि। आवाहयामि। साङ्गं सायुधं सवाहनं सशक्तिं पत्नीपुत्रपरिवारसमेतम् ईशानं दिक्पालकं ध्यायामि। आवाहयामि। इन्द्राद्यष्टदिक्पालकदेवताभ्यो नमः। रत्नसिंहासनं समर्पयामि। पाद्यं समर्पयामि। अर्घ्यं समर्पयामि। आचमनीयं समर्पयामि। स्नपयामि। आचमनीयं समर्पयामि। वस्त्रार्थम् अक्षतान् समर्पयामि। यज्ञोपवीतार्थम् अक्षतान् समर्पयामि। गन्धान् धारयामि। अक्षतान् समर्पयामि। पुष्पाणि समर्पयामि। धूपमाघ्रापयामि। दीपं दर्शयामि। महानैवेद्यं निवेदयामि। ताम्बूलं समर्पयामि। मन्त्रपुष्पं समर्पयामि। सर्वोपचारार्थम् अक्षतान् समर्पयामि। इन्द्राद्यष्टदिक्पालकदेवता प्रसादसिद्धिरस्तु। श्री सत्यनारायण पूजा। अद्य पूर्वोक्त एवं गुण विशेषण
विशिष्टायाम् अस्याम् तिथौ नक्षत्रे राशौ जातस्य शर्मणः मम सकुटुम्बस्य समस्त दुरितोपशमन सर्वापत्शान्तिपूर्वक सकलमनोरथसिद्ध्यर्थम् यथाशक्ति सत्यनारायणपूजाम् करिष्ये। पुष्पाक्षतान् गृहीत्वा नीलवर्णम् पीतवस्त्रम् ध्यायेत् श्रीवत्सभूषितम् गोविन्दम् गोकुलानन्दम् ब्रह्माद्यैरपि पूजितम् श्रीसत्यनारायणस्वामिने नमः। ध्यायामि आवाहये गुणातीतम् सत्यनारायणम् प्रभुम् लोकनाथम् त्रिलोकेशम् कौस्तुभाभरणम् हरिम्। श्रीसत्यनारायणस्वामिने नमः। आवाहयामि। अथ प्राणप्रतिष्ठा। ॐ अस्य श्रीप्राणप्रतिष्ठा महामन्त्रस्य ब्रह्मविष्णुमहेश्वरा ऋषयः ऋग्यजुः साम अथर्वाणि छन्दांसि सकलजगत्सृष्टिस्थितिसंहारकारिणी प्राणशक्तिः परा देवता। आं बीजम् ह्रीं शक्तिः क्रों कीलकम् प्राणप्रतिष्ठापने विनियोगः। आम् अङ्गुष्ठाभ्याम् नमः। ह्रीं तर्जनीभ्याम् नमः। क्रों मध्यमाभ्याम् नमः। आम् अनामिकाभ्याम् नमः। ह्रीं कनिष्ठिकाभ्याम् नमः। क्रों करतलकरपृष्ठाभ्याम् नमः। आं हृदयाय नमः। ह्रीं शिरसे स्वाहा। क्रों शिखायै वषट्। आं कवचाय हुम्। ह्रीं नेत्रत्रयाय वौषट्। क्रों अस्त्राय फट्। भूर्भुवः सुवरोमिति दिग्बन्धः। ध्यानम् रक्ताम्बोदिस्तवोल्लसदरुणसरोजादिरूढाकराब्जैः पाशम् गोदण्डमीक्षूद्भवमणिगुणमभ्यङ्कुशम् पञ्चबाणान् बिभ्राणाश्रुकपालम् त्रिनयनलसितापीनवक्षोरुहाढ्या देवी बालार्कवर्णा भवतु सुखकरी प्राणशक्तिः पराणः। ॐ आं ह्रीं क्रों क्रों ह्रीं आम् अं यं रं लं वं शं शं सं हं लं क्षं अह हंसः सोऽहम् सोऽहं हंसः। अस्याम् मूर्तौ जीवस्तिष्ठतु। अस्याम् मूर्तौ सर्वेन्द्रियाणि वाङ्मनस्त्वच्चक्षुश्रोत्रजिह्वाघ्राणवाक्पाणिपादपायूपस्थानि इहागत्य स्वस्ति सुखम् चिरम् तिष्ठन्तु स्वाहा। आवाहितो भव स्थापितो भव सन्निहितो भव सन्निरुद्धो भव अवकुण्ठितो भव सुप्रीतो भव सुप्रसन्नो भव सुमुखो भव वरदो भव प्रसीद प्रसीद। स्वामिन् सर्वजगन्नाथ
यावत्पूजावसानकम् तावत्त्वम् प्रीतिभावेन बिम्बेऽस्मिन् सन्निधिम् कुरु। क्षीराब्दौ शेषशयन शायिने परमात्मने धर्मादिशरणम् वेदैर्धृतम् रत्नासनम् परम्। श्रीसत्यनारायणस्वामिने नमः। आसनम् समर्पयामि व्यक्ताव्यक्तस्वरूपाय हृषीकपतये नमः। मया निवेदितो भक्त्या ह्यर्घ्योऽयम् प्रतिगृह्यताम्। श्रीसत्यनारायणस्वामिने नमः। अर्घ्यम् समर्पयामि। नारायण नमस्तेऽस्तु नरकार्णवतारक। पाद्यम् गृहाण देवेश मम सौख्यम् विवर्धय। श्रीसत्यनारायणस्वामिने नमः। पाद्यम् समर्पयामि। मन्दाकिन्यास्तु यद्वारी सर्वपापहरम् शुभम्। कथितम् कल्पितम् देव सम्यकाचम्यताम् त्वया। श्रीसत्यनारायणस्वामिने नमः। आचमनम् समर्पयामि। स्नानम् पञ्चामृतैर्देव गृहाण पुरुषोत्तम। अनाथनाथ सर्वज्ञ परमदयाकर करुणिंचमने वेडितिरा। कापाडुमुरा श्रीदेवा। हर हर शंकर श्रीदागना। हर ओम नमः पार्वती पतये। हर हर महादेव शंभो शंकर। अनंड्रा अंदरू हर हर महादेव शंभो शंकर। हर हर महादेव शंभो शंकर। मेहर मनोहर मणिज सहोदर मेहर हारती गुनुमादि गुरु। आदि गुरुडऊ आदि गुरुडऊ आदि गुरुडऊ आदि गुरुडऊ आदिशक्तिवी अवतारुडऊ। ये विधि मेहरा निनु प्रेमिंచెను ఆ విధి మమ్ము నిను ప్రేమించని। ఏ రుచి గణని సేవలో ఏ రుచి గణని సేవలో ఆ రుచి గణని మముని సేవలో। मेहर मनोहर मणिज सहोदर हारती गुनुमादि गुरु। अवतार मेहर बाबा की जय। अवतार मेहर बाबा की जय। अवतार मेहर बाबा की जय। निर्वाण प्रणति प्रिय श्रीसत्यनारायणस्वामिने नमः। स्नपयामि वेदसूक्तसमायुक्ते यज्ञसामसमन्विते स्वरवर्णप्रदे देव वाससी प्रतिगृह्यताम्। श्रीसत्यनारायणस्वामिने नमः। वस्त्रयुग्मम् समर्पयामि। ब्रह्म विष्णु महेशैर्यन् निर्मितम् ब्रह्मसूत्रकम्। तेन यज्ञोपवीतेन प्रीयताम् कमलापतिः। श्रीसत्यनारायणस्वामिने नमः। यज्ञोपवीतम् समर्पयामि।
श्रीकण्ठम् चन्दनम् दिव्यम् गन्धाढ्यम् सुमनोहरम् विलेपनम् सुरश्रेष्ठ चन्दनम् प्रतिगृह्यताम्। जगज्जालपालम् खजत्कण्ठमालम् शरच्चन्द्रबालम् महादैत्यकालम् नभो नीलकायम् दुरावारमायम् सुपद्मासहायम् भजेऽहम् भजेऽहम् सदाम्बोधिवासम् गलत्पुष्पहासम् जगत्सन्निवासम् शतादित्यभासम् गदाचक्रशस्त्रम् लसत्पीतवस्त्रम् हसच्चारुवक्त्रम् भजेऽहम् भजेऽहम् रमाकण्ठहारम् श्रुतिव्रातसारम् जलान्तर्विहारम् धराभारहारम् चिदानन्दरूपम् मनोव्यस्वरूपम् धृतानेकरूपम् भजेऽहम् भजेऽहम् जराजन्महीनम् परानन्दपीनम् समादानलीनम् सदैवानदीनम् जगज्जन्महेतुम् सुरानीकहेतुम् त्रिलोकैकसेतुम् भजेऽहम् भजेऽहम् कृताम्नायगानम् खगाधीशयानम् विमुक्तेर्निदानम् हरारातिमानम् स्वभक्तानुकूलम् जगद्वृक्षमूलम् निरस्तार्थशूलम् भजेऽहम् भजेऽहम् समस्तामरेशम् द्विरेवाभकेशम् जगद्विम्बलेशम् हृदाकाशदेशम् सदा दिव्यदेहम् विमुक्ताखिलेऽहम् सुवैकुण्ठगेहम् भजेऽहम् भजेऽहम् सुराली बलिष्ठम् त्रिलोकी वरिष्ठम् गुरूणाम् गरिष्ठम् स्वरूपैकनिष्ठम् सदा युद्धधीरम् महावीरधीरम् भवाम्बोधिधीरम् भजेऽहम् भजेऽहम् रमावामभागम् तलानग्ननागम् कृताधीनयागम् गतारागरागम् मुनीन्द्रैः सुभीतम् सुरैः